श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीराजगोपालविंशतिः कविताजितकल्लोलिकन्याककान्तवक्षसे करुणादिगुणाढ्याय कमलानिधये नमः। आनन्दबृन्दावनकेलिलोलं श्रीनन्दगोवृन्दपदानुयायी सानन्दगोविन्दपदारविन्दम् आनन्दबृन्दावनमातनोतु। मधुरासविदे कनगरे मधुराकारं किञ्चन दैवं विनतानन्दन विनुतं पुरतो विनतानन्दन दायि विभाति। धन्यतमश्री भीष्मककन्या मञ्जुलदक्षिणपार्श्वमुदारं सत्यालङ्कृत तदितरपार्श्वं सत्यानन्दं वन्दे देवम्। आगमसुरबिलम मञ्जुलकविता बासुरभूसुरभूमिरुट् आसुरवञ्चन भूरिविलासः कार्मकपूर वरमुररि पुरीन्दे सकृत्सभक्ति प्रणतिं विदाय धनुष्पुरी वल्लभाय जनोत्र यद्विन्दति संशृणुध्वं जना मनोनन्दनहेतुभूतं पराङ्कुशत्वं परकालभावं श्रीविष्णुचित्तत्वमतो महत्त्वं श्रीभक्तिसारत्वमतीव मान्यं भक्ताङ्गिरेणुत्वपरिष्कृतं तत् आसाद्य सोऽयं कुलशेखरः सन् योगीन्द्रवाह्नोऽपि भवत्यवन्यां धनुष्पुरी माधवपादपद्म सेवाफलं वर्णयितुं कैशे इष्टे धनुष्पुरीन्द्रो कचशैवलाढ्यं नेत्रोरुमीनं मुखपद्मसद्य यदन्तरङ्गं विनतस्य जन्तोः ततः सरो वा न हि वास एषः चिन्तातरुतलनिलय मुनीश्वर चिन्ताविहरण पदमेवायं कार्मुकनगरी कालपयोधः चिञ्चाभक्तं कथयति भुक्तं धनुष्पुरी मन्मथस्य सौन्दर्यमास्वादयितुं धरेयं विचिन्त्य गोदेति जनिं प्रपेदे श्रीधन्विनव्ये नगरेऽनुरूपम्। धनुष्परं वा किमु धन्विनव्य पुरन्नवभूत् प्राक्तनामुद्युदितं सन्देहमन्तः किल शान्तमेनं नव्यं पदं नामगतं विदत्ते धनुष्पुरीनाथकृताभिलाषां श्रीविष्णुचित्तरसविलोक्य पुत्रीं पदे पदे शार्गधनुस्समेतं निजासु गातासु मुदा विदत्ते गोदानुभूत्या सततं भवत्या धनुष्पुरीनायक एव गोदः जातस्वयं यन्मम चापि गोदः यतो विभाति श्रितपारिजातः गिरीशस्य धनुः किलासीत् पुण्ड्रं धनुः कस्यचिदस्य सूनोः पुरं धनुः किन्विदमस्य जातं धनुष्पुरं नाम कुतोऽन्यथा स्यात् निर्यन्त्रणं परिणमन्ति न यावदेव माकृष्य शार्गधनुषा सहितं भवन्तम् आचार्यरत्नमवदत्तदिहात्र तं त्वां मभ्यागतं कथयतीव धनुष्पुरं नः आह श्रुतिः प्रणवमेव धनुषरान्तः त्वां ब्रह्मलक्ष्ममिह नाम पुरे तदेवं तस्मादिदं प्रणवपट्टणमेव मन्ये चित्रं शरासनपुरे शरलक्ष्यवासः सीतामिव गोदामपि लब्धं किमु कामात् किञ्चिद्वनुरस्यां भुवि साज्यं कृतवांस्त्वं तेनाभवदेतत् किल नामात्र यथार्थं मन्दस्मित मन्दं वद किञ्चिन्मम तत्त्वां किं वा कुम्भभूः कुटारमुनितो लब्धं धनुस्तत्त्वया देशेऽस्मिन् निहितं हितं त्रिजगतां तस्मात् धनुष्पूरिति नामाभूदत्तवा धनुरिति त्वन्मातृवत्वमये मद्धं शोधितभक्तसत्तममनौ त्वद्व्याह्यतेर्वा वद करद्रुतनवनीतं कालमेघाभिरामं कमलनयनमेकं कल्पकं कामितानां कलभमिव कुविलोलं कान्तकल्याणरूपं कलय हृदय कश्चित् किञ्चिदुच्छूणकुच्छिं नन्दानन्दन पादारविन्दयोः स्यन्दाममानमकरन्दसेवया तुन्दिलान् वयममन्दनन्दतून् चापपत्तनजनानुपास्महे विद्यातिर्वेङ्कटशेषसुरेः कटाक्षतोः यः कविराजराजः स श्रीनिधिः श्रीनिधिरागवाक्यः धनुष्पुरीनाथनुतिं वितेने इति श्रीराजगोपालविंशतिः समाप्ता।